वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत्नाम संवत्सरस्य आश्वयुज बहुल नवम्याः मंगलवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य अक्टोबर अष्टादश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साई सरस्वती, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। प्रपंचस्य प्रमुखा टेस्ला वर्तक संस्था पै नामना विनूतन कुशल जनवाणीं आगामी डिसेंबर मासे आविष्कर्तुं ह्यः निर्णयं स्वीकृतवती। एतस्याः कुशल चलवाण्याः मूल्यं 70,000 80,000 यावत् भवेत् इति। भारतस्य गृहमंत्री अमित शाह महोदयः ह्यः मध्य प्रदेशस्य भोपाल नगरे देशे एव प्रथमवारं वैद्य विद्यायाः हिंदी पाठ्यक्रमान् प्रारभ्य भाषणं कुर्वन् भारतस्य स्वतंत्रतायाः अमृत महोत्सवानाम् अवसरे एतत् विशेष दिनं भवति। भविष्ये एतत् दिनं सुवर्णाक्षरैः लेखयामः इत्येवं सूचितवान्। भारतस्य प्रधानी नरेंद्र मोदी महोदयः ह्यः देशे 75 डिजिटल वित्तकोश केन्द्राणि अंतर्जाल माध्यमेन प्रारभ्य देशस्य आर्थिक रंगं संपोषयितुं एतानि विशेष रूपेण कार्यं करिष्यन्ति इत्येवं उक्तवान्। चेन्नई नगरस्य जयंतीलाल नामनः प्रमुख स्वर्णापणिकः दीपावली पर्वदिनस्य अवसरे स्वस्य आपणे कार्यं कृतवद्भ्यः दशकर्मकरेभ्यः द्वैकयानानि प्रोत्साहकरूपेण प्रदातुं ह्यः निर्णयं स्वीकृतवान्। राजस्थान राज्यस्य जवाहर नगरे विद्यमानं मरुधर ग्रामीण वित्तकोशं ह्यः मध्याह्ने एकः चोरः प्रविश्य छुरिकया अधिकारिणः भाययितुं प्रयत्ने कृते सति पूनम गुप्ता नामनी वित्तकोषाधिकारिणी धैर्येण कर्तर्या चोरं भाययित्वा तम आरक्षालयं संप्रेषितवती। गंगा सागरे अधुना उपरितलावर्तनमेकं अभिभूतं अस्ति। एतत् अल्पपीडनं आगामी 20 दिनांकं यावत् सित्रांग नामना झंझावात रूपेण परिवर्तितुं अवकाशः अस्ति। एतस्य प्रभावेण तेलंगाना आंध्र प्रदेशः ओडिशा पश्चिम वंगः इत्यादिषु राज्येषु अतिवृष्टेः संभावना इति पर्यावरण शाखा ह्यः सूचितवती। इति वार्ताः। अद्यतनं सुभाषितम्। न्यायोपार्जित वित्तेन कर्तव्यं ज्ञानरक्षणम्, अन्यायेन तु यो जीवेत सर्वधर्म बहिष्कृतः। भावः। न्यायमार्गेण धनस्य समुपार्जनं कुर्यात्। निरन्तरं धर्माधर्म विवेक ज्ञानस्य संरक्षणं कुर्यात्। अन्यायेन जीवितः जनः सर्वधर्मेभ्यः अपि बहिष्कृतः भवति इति।